రుద్రకవచం గ్రహపీడల నివారణకు రోగపీడల నివారణకు భయ నివారణకు ఈ రుద్రకవచాన్ని పఠిస్తే అవన్నీ నశిస్తాయి ప్రతిరోజు ప్రదోష వేళ ఈ కవచం పటిస్తే గనక శివానుగ్రహం తప్పక లభిస్తుంది రండి రుద్రకవచాన్ని మనం పఠిద్దాం अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य रुद्रकवचस्तोत्रमहामन्त्रस्य दूर्वासा ऋषिः अनुष्टुप्छन्दः त्र्यम्बकरुद्रो देवता ॐ बीजं ह्रीं शक्तिः प्रों मम जपे विनियोगः रामित्यादिषड् दीर्घ षडङ्गन्या सह ध्यानम् शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पासञ्च घण्टां प्रलय हुतवहं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीसं दूर्वासौ वाचा प्रणम्य शिरसा देवं स्वयं भुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे चाग्रतः पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वरः पातु ललाट नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुः नासिकायां सदा शिवः वागीसः पातु मे जिह्वामोष्ठौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहूंश्चैवपि न हृदयं मे महादेवा ईश्वरो व्यात्नान्तरं नाभिं कटिं सवक्षश्चा पातु सर्वमुमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदा शिवः सर्वं रक्षतु सर्वे सहा गात्राणि च यथाक्रमं वज्रशक्तिधरं चैव पाशाङ्कुशधरं तथा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैवा वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु मां शीतोष्णादधकालेषु तु हि न द्रुमकण्टके निर्मनुष्ये समे मार्गे त्राहि मां वृषभध्वजा इच्छेतद्रुद्रकवचं पवित्रं पापनाशनं महादेव प्रसादेन ममाख्यातं समासेन न भयं विन्दति क्वचित् प्राप्नोति परमा आरोग्यं पुण्यमायुष्यवर्धनम् विद्यार्थी लभते विद्यां धनार्थी लभते धनम् कन्यार्धी लभते कन्यां नभयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्धि मोक्षमाप्नुयात् त्राहित्राहि महादेवा त्राहित्राहित्रयी मया त्राहि मां पार्वतीनाधा त्राहि मां त्रिपुरान्तका पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवे सा त्राहि मां जगदीश्वर शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैवात्राहि मां भक्तवत्सलां त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणम् कर्मणा मनसा चैवा त्वं बुद्धिंश्च यथा ज्वर सदा ज्वरभयं चिन्धि सर्वज्वरभयं चिन्धि ग्रहभयं चिन्धि सर्वशत्रून्निवर्त्यापि सर्वव्याधिनिवारकम् अस्य रुद्रलोकं स गच्छति श्रीरुद्रलोकं स गच्छत्योन्नम इति स्कन्दपुराणे दूर्वासप्रोक्तं श्रीरुद्रकवचम्